अत्र पूर्वं कानिचित् सूत्राणि अस्माभिः पठितानि, तथापि पुनरेकवारं तेषाम् अवलोकनं स्यादिति धिया एतानि सूत्राणि विवेचयामि। सदनित्यं द्रव्यवत् कार्यं कारणं सामान्यविशेषवदिति द्रव्यगुणकर्मणाम् अविशेषः इति अष्टमं सूत्रम्। सत् अनित्यं द्रव्यवत् कार्यं कारणं सामान्यविशेषवत् इति षट् प्रकाराः दर्शिताः, षट् धर्माः दर्शिताः। एते षट् धर्माः द्रव्यगुणकर्मणां साधर्म्यम्, अविशेषः नाम साधर्म्यम्। सत् पूर्वे मया एकवारं व्याख्यातम्। सद् इत्यस्य अर्थः सत्तावत्, अर्थात् सत्ताजातिमत् इत्यर्थः। सद् इत्यस्य अर्थः सत्ताजातिमत्। द्रव्यं गुणः कर्म च इति त्रिकं सत्ताजातिमत्। सत्तारूपजातिः द्रव्ये गुणे कर्मणि च वर्तते इत्यतः सत्ताजातिमत्वम् एतेषु त्रिषु वर्तते। अतः द्रव्यगुणकर्मणां साधर्म्यं सत्ताजातिमत्वम्। तदेव सत् शब्देन उक्तम्। सूत्रेषु अल्पाक्षरैः लक्षणानि उच्यन्ते इत्यतः सत्ताजातिमत् इति कथनकाले सत् इति प्रयुक्तम्। सत्ताजातिमत् सत्ताजातिमत्वम् इति कथने संक्षेपेण सदित्युक्तम्। समानमेव अर्थः, अर्थास्तु समानः। कथं? सद् इत्यस्य ताल् प्रत्यये योजिते सत्ता इति भवति। सत् भवति द्रव्यं, धर्मी। ताल् प्रत्ययस्य योजने धर्मो जायते, अर्थात् सत्त्वं वा सत्ता वा धर्मः भवति। सत्तारूपिणी या जातिः तादृश जातिमान् द्रव्यं वा गुणो वा कर्म वा भवति। एवञ्च सत्ताजातिमत्वम् इति पुनः तो भावप्रत्ययोजिते धर्मः भवति। एवञ्च मतु प्रत्ययस्य त्वत्ताल् प्रत्ययोश्च विरुद्धस्वभावत्वात्, अर्थात् यत्र मतु प्रत्ययः योज्यते धर्मी अर्थः प्राप्यते, यत्र च त्वं प्रत्ययः योज्यते धर्मः अर्थः प्राप्यते। एवञ्च जातिः सत् इति धर्मीवाचकं, सत्ता इति धर्मवाचकं, सत्तावान् इति धर्मीवाचकं, सत्तावत्वमिति धर्मवाचकं, सत्तावत्वान् इति पुनः धर्मीवाचकम्। एवं रूपेण धर्मीधर्मवाचकत्वं परिवर्तयितुं शक्यते। अतएव सत्ताजातिमत् सत्तावत् इति यः अर्थः सः सद् इत्यस्यापि स एव अर्थः। सत्ता इत्यस्य अर्थः सः सत्तावत्वम् इत्यस्य स एव अर्थः। एवञ्च एवं सदिति कथनेन सत्ताजातिवत् इति कथित इति तस्य तात्पर्यं गृहीतव्यम्। वस्तुतस्तु अस्ति इत्यस्य प्रयोग सत्ता इति सत्ता जातिः कथं स्वीक्रियते इत्युक्ते एवं चिन्तनीयं। पूर्वं मया एतद् विस्तरशः एकस्मिन् दिने उक्तम्। अस्ति इति प्रयोगः शास्त्रे व्यवहारेषु, शास्त्रं त्यज्यतां, लौकिकानां व्यवहारेषु अस्ति इति प्रयोगः कुत्र कुत्र भवति। पुनरेकवारं स्मारयामि, भवन्तः तत् स्मर्तुं शक्नुवन्ति। सत् अस्ति इति प्रयोगः प्रमेयार्थे भवति। उदाहरणं कोऽपि न कथयति अप्रमेयम् अस्ति इति। उदाहरणं शुक्तिरूप्यम् अस्ति इति कोऽपि न कथयति। शुक्तिरूप्यम् अभासत, शुक्तौ रूप्यं भासते, शुक्तिरूप्यम् अस्ति इति कोऽपि न कथयति।
किमर्थं न कथयति? तस्य स्वरूपमेव नास्ति, शुक्तिरूप्यस्य स्वरूपमेव नास्ति। एवं रज्जौ सर्पः वर्तते, रज्जौ सर्पः अस्ति इति कोऽपि न कथयति, अपि तु रज्जौ सर्पः भासते इति कथयति। एवञ्च अस्ति इत्यस्य अर्थः स्वरूपं स्वरूपम् इत्यर्थः। तेन यस्य यस्य स्वरूपमस्ति तदेव अस्ति, यस्य स्वरूपं नास्ति तन्नास्ति। अतएव यन्निस्वरूपं तत्स अनन्ध्यासुतः निस्वरूपः। एवं निस्वरूपाणि यानि वस्तूनि भवन्ति, यथा स्क्वेयर सर्कल इत्युच्यते, अर्थात् त्रिकोणवृत्तं। त्रिकोणवृत्तम् इति किमपि न भवति, यद्वृत्तं तद्वृत्तं, यत् त्रिकोणं तद्त्रिकोणं। चतुष्कोणवृत्तं न भवति। एवञ्च त्रिकोणवृत्तम् इति कश्चन अर्थः एव लोके नास्ति। अतएव तत् प्रमेयं न भवति, अतएव अस्ति इति नोच्यते। अतएव यन्निस्वरूपं तन्नास्ति इति अस्ति इत्यस्य अर्थः प्रमेयम् इत्यर्थः। अस्ति इति कोऽपि लोके उच्यते चेत्, अयम् अर्थः अस्ति चेत् अस्य प्रमेयम् इत्यर्थः। अतएव षट्सु पदार्थेषु सद्व्यवहारः यः वर्तते स व्यवहारः प्रमेयत्व व्यवहारः। प्रमेयं पदार्थः अयम् इति व्यवहारदृष्ट्या सत् अस्ति इति प्रयोगः लोके एकः। सर्वेषु पदार्थेषु अस्ति इति प्रयोगः भवति, प्रमेयत्वार्थे भवति। द्वितीयः अस्ति इति प्रयोगः भावार्थे भवति। अयं भवति, अभावस्तु न भवति। यः भवति सः अस्ति इत्युच्यते। अतएव भूतले अयं घटः अस्ति, अयम् आत्मा अस्ति इत्यस्य अस्ति इत्यस्य यत् प्रथमक्षणे प्रथमप्रतीतौ अस्ति इति प्रतीयते सः भावः, प्रथमक्षणे यः नास्ति इति प्रतीयते सः अभावः। उदाहरणं घटो नास्ति इति प्रतीयते। घटो नास्ति इति यः प्रतीयते सः घटाभावः, यद्यपि सस्वरूपः, परन्तु तत् नास्ति इति प्रथमक्षणे व्यवह्रियते इत्यतः सः अभावः इत्युच्यते। अस्ति इति घटः अस्ति इति उच्यते खलु। घटः अस्ति, नास्ति इति घटस्य अभावः व्यवह्रियते, अस्ति इति घटः व्यवह्रियते। एवञ्च घटादिद्रव्यं भावः, घटाभावादि पदार्थः अभावः। एवञ्च अभावेषु अस्ति इति प्रयोगो नास्ति, भावेष्वेव अस्ति इति प्रयोगः अस्ति। अर्थात् अस्ति इति प्रयोगस्य अर्थः भावत्वं षट्सु भावेषु भवति। अस्ति इति प्रयोगः त्रिषु पदार्थेषु अपि अस्ति। तत् किं? द्रव्यं गुणः कर्म, एतेषु त्रिषु सामान्यम् अस्ति इति कोऽपि न वदति। सामान्यं परिकल्पितः पदार्थः। सामान्यं सामान्येन सत्तादिजात्या पदार्थानां व्यवहारः क्रियते स्म। अतः सत्ता अस्ति इति कोऽपि अस्ति इति भवति प्रमेयम् इत्यर्थः तस्य अर्थः। एवं सत्ता अस्ति इति, सत्ता अस्ति, समवायो अस्ति इति व्यवहारः न भवति इत्यतः सत्तादिषु अर्थात् सामान्यं विशेषः समवायश्च इत्येतस्मिन् त्रये अस्ति इति व्यवहारः नास्ति, अपि तु द्रव्यमस्ति, गुणः अस्ति, कर्म अस्ति इति व्यवहारः अस्ति लौकिकानां। तस्य अर्थः सत्तावद् इत्यर्थः। अर्थात् सत्तारूपजातिमत्वम् अस्ति इत्यतः द्रव्यमस्ति, गुणः अस्ति, सामान्यमस्ति, कर्म अस्ति इति व्यवह्रियते। एतत् सत्ताजातिमत् इत्यस्मिन् अर्थे। अतएव सदिति द्रव्यगुणकर्मणाम् अविशेषः। एवञ्च एतस्मिन् अर्थे प्रमेयत्वार्थेन भावत्वार्थेन अपि तु सत्ताजात्यर्थे सत्ताशब्दं सत्शब्दस्य प्रयोगः द्रव्यगुणकर्मसु दृश्यते। एवम् अग्रे आधेयत्वार्थे प्रयोगः दृश्यते। यथा अयं घटः भूतले अस्ति इति प्रयोगः आधेयत्वार्थे, न तु सत्तार्थे। आधेयत्वार्थे अर्थात् अयं घटः भूतले अस्ति, जलं घटे अस्ति इत्यस्य अर्थः जलं घटे आधेयम् इत्यर्थः। एवञ्च आधेयत्वार्थे प्रयोगः। यत् नाधीयते अर्थात् आकाशादिपदार्थेषु अवृत्तिमपदार्थेषु अस्ति इति प्रयोगो नास्ति। आधेयत्वार्थे अस्ति इति प्रयोगः नास्ति। एवम् अन्योपि अस्ति इति प्रयोगः अस्ति। यथा
कश्चित् प्रयोग प्रयोग कश्चित् गृहे गृहे घर में कोई नहीं है, काम काम वाली बैठी है, तब कोई आके पूछेंगे घर में कोई नहीं है क्या? घर में कोई नहीं है, नहीं आप है ना, काम वाली है, तो उनको बोल सकते हैं हम आप है, लेकिन वो बताएंगे घर में कोई नहीं है। घर में बच्चे रहेंगे, घर में बूढ़े बूढ़ा एक सोया है, एक एक वृद्धः स्वपिति, अनन्तरं बालाः क्रीडन्ति, कर्म कर्म करोति या महिला सापि अस्ति, तथापि यदा भवन्तः पृच्छन्ति कोऽपि गृहे अस्ति वा, कोऽपि नास्ति इति कथयति। कोऽपि नास्ति इत्यस्य अर्थः नास्ति इत्यस्य को अर्थः, कोऽपि नास्ति, अस्ति इत्यस्य भवतां प्रश्नस्य अर्थः गृहे न मम प्रयोजनं सम्पादयितुं यः अस्ति सः अस्ति वा इत्यर्थः। अर्थात् यजमानः अस्ति वा, अथवा यः मम कार्यं कर्तुं शक्नोति तादृशः अस्ति वा इत्यर्थः। अथवा बालाः, बालानां सत्य किं प्रयोजनं, वृद्धानां सत्य किं प्रयोजनं, कर्मकारिणां सत्य किं प्रयोजनं, यः मम प्रश्नानाम् उत्तरं दातुं समर्थः तादृशः उत्तरदायी अस्ति वा, प्रयोजनसम्पादकः अस्ति वा इत्यर्थः। एवञ्च अस्ति इत्यस्य अर्थः प्रयोजनकारी इत्यर्थः, अर्थक्रियाकारी इत्यर्थः। अतः लोकेषु अस्ति शब्दस्य प्रयोगः नानार्थेषु प्रयोगात् अत्र अस्ति इति शब्दस्य सद् इत्यस्य अर्थः सत्तावान् इत्यर्थः। एवं शास्त्रविवेचनपूर्वकम् अस्माभिः अर्थः अवगन्तव्यः। अनित्यं, पुनः किञ्चित् विस्तरेण गच्छामः। अनित्यम् इत्युक्ते ध्वंसप्रतियोगी इत्यर्थः। अनित्यम् इत्यस्य ध्वंसप्रतियोगी इत्यर्थः। अर्थात् ध्वंसप्रतियोगी इत्यस्य को अर्थः, यः नश्यति सः ध्वंसप्रतियोगी, यस्य नाशो भवति सः ध्वंसप्रतियोगी। द्रव्यं गुणः कर्म च नाशप्रतियोगी अस्ति। किमर्थं? तस्य नाशो जायते, द्रव्यस्य कस्मिंश्चित् दिने नाशो। तर्हि परमाणुवादीनां न जायते खलु? सत्यं, परमाणु नाशः नास्ति, परमाणोः नाशो नास्ति, आकाशादीनां द्रव्याणां नाशो नास्ति। तथापि अनित्यनिष्ठ उपाधिमत्वं तावत् अनित्यं यत् द्वणुकादिकमस्ति तद्वृत्ति यः उपाधिः, तादृश उपाधिमत्वं तावत् तादृश जातिमत्वं वा उपाधिमत्वं वा नित्यद्रव्येषु अपि अस्ति। यथा अनित्यं घटः, अनित्यद्रव्यवृत्तिः जातिः नाम पृथिवीत्वजातिः, तद्वत्त्वं परमाणुपि अस्ति इत्यतः अनित्यम् इत्यस्य अर्थः अनित्यनिष्ठ अनित्यवृत्ति उपाधिमत्वम् अनित्यवृत्ति जातिमत्वम् इत्यर्थः। अतएव ध्वंसप्रतियोगी वृत्ति पदार्थ विभाजक उपाधिमत्वम्, ध्वंसप्रतियोगी वृत्ति पदार्थ विभाजक इति किमर्थमुक्तं? तत्र घटत्वादिः अन्यः धर्माः स्वीकर्तव्याः न स्वीकर्तव्याः इति कृत्वा तत्र पदार्थविभाजक उपाधिः इति उक्तं। पदार्थविभाजक उपाधिः देवत्वमेव, तदेव स्वीकृत्य वक्तव्यम्। अत एव अनित्यम् इत्यस्य नाशप्रतियोगिवृत्ति पदार्थविभाजक उपाधिर्नाम द्रव्यत्वं, तद्वत्त्वं द्रव्येषु सर्वत्र अस्ति, परमाणुपि अस्ति इत्यतः परिहारः सञ्जातः। एवञ्च अनित्यम् इत्यस्य अर्थः एषः। अनित्यं कार्यमिति अग्रे अस्ति खलु, अनित्यम् इत्यस्यापि सेव अर्थः, कार्यमित्यपि सेव अर्थः, कार्यम् अनित्यमेव भवति न। अनित्यम् इत्यस्य ध्वंसप्रतियोगी इत्यर्थः, कार्यम् इत्यस्य प्रागभावप्रतियोगी इत्यर्थः। एवञ्च यत् कार्यं तदनित्यं भवेदिति नास्ति नियमः, यदनित्यं तत् कार्यं भवेदिति नास्ति नियमः। एवञ्च ध्वंसप्रतियोगिनि अनित्यं प्रागभावप्रतियोगी कार्यम्। अत्रापि एवमेव प्रागभावप्रतियोगिवृत्ति पदार्थविभाजक उपाधिमत्वम् इति परिष्करणीयम्। अन्यथा किञ्चित् कार्यं भवति, किञ्चित् अकार्यं नित्यं वस्तुपि भवति खलु आकाशादिकं, तत्र कार्यत्वं कथम् इति पृष्टे कार्यं घटः, तद्वृत्तिः पदार्थविभाजक उपाधिः द्रव्यत्वं तद्वत्त्वम् आकाशेऽपि अस्ति इत्यतः कार्यवृत्ति पदार्थोभाजक उपाधिमत्वं तत्रापि भवति इत्यतः न संभवः न व्याप्तिः। मध्ये द्रव्यवद् इत्युक्तमस्ति।
द्रव्यवद् इत्युक्ते समवायेन द्रव्यवद् इत्यर्थः। द्रव्यं यस्मिन् अस्ति, द्रव्यं कस्मिन् भवति, द्रव्यं द्रव्यान्तरे भवति। कथं? घटः स्व अवयवेषु कपालादिषु भवति, कपालः स्वावयवेषु, एवं तत्तदवयवाः तत्तद् अवयवेषु भवन्ति। अन्ततो गत्वा धणुकं चणुकं धणुके, धणुकं तावत् परमाणु इत्येवं क्रमेण परमाणु धणुकानि सन्ति धणुके, परमाणु तृणुकाः सन्ति तृणुके, चतुर्णुकाः सन्ति चतुर्णुके। एवं रीत्या द्रव्यवत्वं सर्वेषु पदार्थेषु अस्ति, सर्वेषु द्रव्येषु अस्ति। द्रव्यवत्वं द्रव्यवद् वृत्ति पदार्थ विभाजक उपाधिमत्वम् इत्यत्र पर्यवस्यति। अतएव तद् पदार्थ विभाजक उपाधिपर्यन्तं गन्तव्यं। तेन सर्वत्र लक्षणसमन्वयः भवति इत्यतः द्रव्यवद्वृत्ति पदार्थ विभाजक उपाधिमत्वम् इत्यत्र तात्पर्यं वर्णितं व्याख्याकारेण। एवमेव कारणं, पदार्थाः कारणं भवन्ति, सर्वे पदार्थाः कारणं भवन्ति इति नास्ति। अतएव कारणत्वं यत्र अस्ति तत् गृहीत्वा कारणवृत्ति पदार्थ विभाजक उपाधिमत्वं सर्वत्र भवति, तथा परिष्कारः कर्तव्यः। कार्यं जातं कारणं जातं, सामान्य विशेषवत्, सामान्यं विशेषश्च। सामान्यं नाम साधारण धर्मः, विशेषो नाम विभाजक धर्मः। एवञ्च विभाजक धर्म, सामान्य धर्मः विभाजक धर्मश्च इत्येतद्वयं यस्मिन् भवति तत् सामान्य विशेषवत्, तच्च द्रव्यगुणकर्मस्य एव, अन्यत्र सामान्य विशेषवत्वं न भवति। सामान्य विशेषवद्वृत्ति द्रव्यत्व पदार्थ विभाजकोपाधिमत्वम् एतेषु एव अस्ति इत्यतः तद् वर्णितं सूत्रकारेण। सद नित्यं द्रव्यवत् कार्यं कारणम् सामान्य विशेषवदिति द्रव्य गुण कर्म कर्मणाम् अविशेषः इत्युक्तम्। एवं सदनित्यं द्रव्यवत् कार्यं कारणं सामान्य विशेषवदिति इति प्रकारः अर्थः। सदिति इत्यस्य अर्थः, सदिति इत्यस्य अर्थः सत्प्रकारः इत्यर्थः। क्षम्यताम्। एवञ्च इति शब्दस्य अर्थः प्रकारः इत्यर्थः। प्रकारः नाम तद् धर्मः इत्यर्थः। सदिति उच्यते खलु। सत् इत्युक्ते धर्मी, सदिति इत्युक्ते सत्त्वं, सर्वत्रापि एवमेव नियमः। अनित्यम् इति इत्युक्ते अनित्यत्वम् इत्यर्थः। द्रव्यवत् इत्युक्ते द्रव्यवत्वम् इति करणेन। एवञ्च इति करणेन प्रकारः ज्ञायते। कथमिति? कारणमिति उच्यते। इदं कारणमिति उच्यते इत्युक्ते कारणमिति अविशेषः इत्युक्ते कारणत्वम् अविशेषः इत्यर्थः। सदिति अविशेषः इत्युक्ते सत्त्वम् अविशेषः इत्युक्ते द्रव्यगुणकर्मणां सत्त्वम् अविशेषः इत्यर्थः। एवं सर्वत्रापि अवगन्तव्यम्। अत्र अग्रे केचन विशेषाः व्याकरण सन्ति, परन्तु ते विशेषाः क्वचित् उपस्कारमेव गृहीत्वा अहं कथयामि। अन्यत् सर्वं नाधिकं पश्यामि, यतः विवृत्त्यादि व्याख्यानेषु प्रायशः उत्सूत्रितं किञ्चित् व्याख्यातमस्ति, अर्थात् वैशेषिक अनभिमतं किञ्चित् व्याख्यानं तत्र दृश्यते। अतः तादृशव्याख्यानानि बहूनि
नादर्तव्यानि इति मे मतं। वैशेषिकमतं पुरस्कृत्य वैशेषिकमतरीत्या व्याख्यानम् उपस्कारस्य वर्तते। तदहं भवन्तः तदेव पठन्तु इति कथयामि। अन्यव्याख्यानेषु कदाचित् मया दृष्टं वेदान्तवासनादिना वैशेषिकं व्याख्यानं कृतमस्ति, तत् सम्यक् न। द्रव्यगुणयोः सजातीयारम्भकत्वं साधर्म्यम्। द्रव्यं गुणः इत्येतद्द्वयं द्रव्यान्तरं गुणान्तरं च आरभते। द्रव्यं द्रव्यान्तरं, गुणः गुणान्तरं च। यथा परमाणु, पृथ्वी परमाणुः द्वणुकम् आरभते। आरभते नाम द्वणुकस्य कारणं भवति इत्यर्थः। द्वणुकम् उत्पादयति इत्यर्थः। परमाणुः पृथ्वी परमाणुद्वयं यदा संयुक्तं भवति तदानीं द्वणुकम् उत्पादयति। द्वणुकम् आरभते इत्यस्य अर्थः। आरभते इत्यस्य अर्थः द्वणुकम् उत्पादयति इत्यर्थः। एवमेव द्वणुकत्रयं मिलित्वा द्वणुकत्रयं चतुरणुकम् आरभते, चतुरणुकम् उत्पादयति इत्यर्थः। एवञ्च पृथ्वी परमाणुः पृथ्वी द्वणुकं, पृथ्वी द्वणुकं पृथ्वी त्रणुकं, पृथ्वी त्रणुकं पृथ्वी चतुरणुकं, पृथ्वी चतुरणुकं पृथ्वी पञ्चाणुकम् इत्येवं क्रमेण द्रव्येषु द्रव्यं सजातीय द्रव्यान्तरम् आरभते इति दृष्टम्। परन्तु पृथ्वी परमाणुभिः जलं न जायते, जलपरमाणुभिः पृथ्वी न जायते। घटोत्पत्त्यर्थं जलं मृदूकरणाय जलम् उपयुक्तं चेदपि तत् जलं न कथञ्चिदपि घटस्य समवायकारणं भवति। तत्तु निमित्तकारणं भवति। घटोत्पादनाय निमित्तकारणं जलमपि भवति, परन्तु घटः केन द्रव्येण जातः इत्युक्ते पृथिवी परमाणुना एव जातः। पृथिवी परमाणुना, पृथिवी द्वणुकेन, पृथिवी त्रणुकादिना एव घटः उत्पन्नः। एवञ्च सजातीय द्रव्येणैव द्रव्यम् आरभ्यते, द्रव्यम् उत्पद्यते इत्यर्थः। विजातीय द्रव्येण विजातीयस्य उत्पत्तिः न भवति। द्रव्यस्य अथ द्रव्येषु पृथिव्याः उत्पत्तिः, जलेन जलस्य उत्पत्तिः तेषां न भवति। एवञ्च द्रव्यं सजातीय द्रव्यमेव आरभते। सजातीय द्रव्य आरम्भकत्वं नाम समवायकारणत्वं, सजातीय द्रव्य समवायकारणत्वं द्रव्यस्य। एवमेव विजातीय सजातीय गुण आरम्भकत्वं नाम समवायकारणत्वं, सजातीय गुण समवायिकारणत्वं गुणस्यैव। एवञ्च द्रव्यगुणयोः अयं स्वभावः। अतः द्रव्यगुणयोः सजातीय आरम्भकत्वं दृश्यते, साधर्म्यं दृश्यते। अन्येषु तथा नास्ति। द्रव्यं गुणम् आरभते, परन्तु द्रव्यं विजातीय द्रव्यं न आरभते। एवं गुणः गुणान्तरम् आरभते, गुणः द्रव्यमपि आरभते, द्रव्यस्यापि कारणं भवति, परन्तु विजातीय गुणं, यथा उदाहरणं रूपं रूपमेव उत्पादयति, रूपं संयोगं न उत्पादयति असमवायकारणरूपेण। यतः इदानीम् अवयवस्य रूपम् अवयवेषु तन्तुषु यद्रूपं तत् पटेपि भवति। एवं तन्तुरूपं पटरूपं प्रति कारणं भवति सजातीयस्य, न तु विजातीयस्य। एवञ्च एवं रसः रसान्तरं जनयति। परमाणुगत नीलरूपादिकं द्वणुकादिगतं नीलरूपादिकम् आरभते इति दृष्टं। तस्मात् सजातीय आरम्भकत्वं, सजातीय आरम्भकवृत्ति पदार्थविभाजक उपाधिमत्वम् इत्यर्थः। किमर्थं? द्रव्ये गुणे वा क्वचित् द्रव्यारम्भकत्वं घटाः घटान्तरं न जनयति चेदपि सजातीय आरम्भकवृत्ति, आरम्भकं परमाणुः, तद्वृत्ति द्रव्यत्व पदार्थविभाजक उपाधिर्नाम द्रव्यत्वं, तद्वत्वं सर्वेषु द्रव्येषु अस्ति इति कृत्वा एवञ्च जातिघटित उपाधिघटितलक्षणपर्यन्तमपि गन्तव्यम्। अथ उपाधिघटितत्वं नाम उपाधिपर्यन्तं नेतव्यं। सजातीय आरम्भकवृत्ति पदार्थोपाजक उपाधिमत्वम् इति पर्यन्तं लक्षणं नेतव्यम् इति तात्पर्यम्। अन्यथा अव्याप्तिर्भवति, क्वचित् अव्याप्तिर्भवति।
द्रव्याणि द्रव्यान्तरमारभन्ते गुणाश्च गुणान्तरम् तदेव विवृतमत्र पूर्वोक्तमेव स्पष्टयति द्रव्यं द्रव्यान्तरमारभते गुणः गुणान्तरम् इति पूर्वोक्तस्यैव विवरणमिति तदनन्तरं च कर्म कर्मसाध्यं न भवति कर्म कर्मसाध्यं न विद्यते कर्म कर्मसाध्यं न भवति कथं कर्म कर्मसाध्यं न भवति यद्यपि द्रव्ये गुणे च गुणान्तर द्रव्यान्तरारम्भकत्वं गुणान्तरारम्भकत्वं दर्शितं परन्तु कर्मणि निषेधः क्रियते एकं कर्म द्वितीयं कर्म न आरभते कर्मणः नदेव कारणं न तु कर्म कर्मान्तरं न जनयति इति निषेधः कृतः एवञ्च एतादृशानि यानि मूलसूत्राणि सन्ति एक्सियम्स् इति भवन्तः स्वीकुर्वन्तु एक्सियम्स् एतद्द्वारा वैशेषिकशास्त्रस्य निर्माणं जातं निर्मितिः जायते सो मूलसूत्राणि एतानि एक्सियम्स् इति उच्यन्ते तत् द्वारा समग्रस्य वैशेषिकशास्त्रस्य निर्मितिः जाता वर्तते यथा अस्माकं भवनेषु मूलस्तम्भादिकं भवति तदा यदाश्रित्य समग्रं भवनं तिष्ठति तथा एतानि मूलसूत्राणि so the axioms construct the either they construct or they constrain they are the constraints to construct the building पूर्वं यदुक्तं तद् axiom this द्रव्यं द्रव्या सव्याति द्रव्यान्तरमेव जनयति इति एकम् axiom कर्म कर्मसाध्यं न विद्यते इति constraint एतत् कर्तुं न शक्यते एषः नियमः नाङ्गीकृतः कश्चन नियमः कृतः एषः नियमः नाङ्गीकृतः एतेन समग्रव्यवस्थायाः यथा तत्र विरोधः न स्यात् कांट्रडिक्शन न स्यात् तथा निर्माणं कृतमस्ति किमर्थं कर्म कर्मान्तरं नारभते इत्यतः कर्म कर्मसाध्यं प्रमाणं नास्ति तथा सजातीयारब्ध द्रव्यगुणयोः इव कर्मसाध्ये कर्मणि प्रमाणं नास्ति इत्यर्थः किं तात्पर्यम् इदमत्र आकूतं कर्म यदि कर्म जनयेत् एकं कर्म कर्मान्तरं यदि जनयति तर्हि स्वोत्पत्त्यनन्तरमेव जनयेत् शब्दवत् उदाहरणं पश्यन्तु एकं कर्म उत्पन्नम् अर्थात् मयि मम हस्ते कर्म उत्पन्नं तर्हि द्वितीयक्षणे कर्मान्तरं जनयेत् चेत् स्वोत्पत्त्यनन्तरमेव जनयेत् तथा शब्दवत् शब्दः शब्दान्तरं कदा जनयति प्रथमं शब्दः जायते तस्य अस्तित्वं भवति तदनन्तरं सः शब्दान्तरं जनयति एवञ्च तथा च पूर्वकर्मणैव यावत् संयोगिद्रव्येभ्यः विभागे जनिते द्वितीयं कर्म केन सह विभागं जनयेत् विभागस्य संयोगपूर्वकत्वात् प्रयोगात् च अधिकरणे अनुत्पन्नत्वात् विभागाजन्ये तु कर्मलक्षणक्षतेः कर्मलक्षणं किम् इति पृष्टे व्हाट इज कर्म विभागजनकत्वं क्रियायाः लक्षणं यत् कर्म भवति तद् विभागजनकं भवति अवश्यमेव अर्थात् एवं कर्म जायते चेत् स्पन्दः जायते पूर्वविभागः जातः इत्यर्थः विभागजनकत्वं कर्मणः लक्षणं स्वीकृतमस्ति तर्हि प्रथमक्षणे यत् कर्म जातं तत् विभागं जनयति द्वितीयक्षणे यत् कर्म जायते पुनः तदपि विभागान्तरं जनयति इति वक्तव्यम् अन्यथा कर्म न भवति तर्हि कस्मात् विभागः इति वक्तव्यं प्रथमक्षणे तावत् द्रव्यम् एवं संयुक्तमस्ति विभागः जातः कर्म जातं विभागः जातः द्वितीयक्षणे यदि कर्म जातं तर्हि तत्कर्म कयोर्मध्ये कुत्र विभागं जनयति इति वक्तव्यं तु न शक्यते वक्तुं तर्हि वक्तव्यं नैव द्वितीयक्षणेपि पुनः विभागः जायते यदा यदा कर्म जायते पुनः द्वितीयक्षणेपि विभागः जायते तत् पूर्वसंयुक्त आकाशस्य विभागः अथवा देशस्य विभागः जायते इति वक्तव्यं द्रव्यस्य तद् वक्तुं शक्यते परन्तु तावता तत् संयोगः जनितः स्यात् खलु पूर्वविभागः जातः तदनन्तरम् उत्तरदेशसंयोगः भवेत् उत्तरदेशसंयोगानन्तरं तत् संयोगं नाशयित्वा विभागं जनयितुं क्रियान्तरं स्यात्
परन्तु मध्ये क्षणव्यवधानम् अस्ति। तत्र प्रथमक्षणे विभागः, प्रथमक्षणे क्रिया, द्वितीयक्षणे विभागः, तृतीयक्षणे संयोगः, चतुर्थक्षणे क्रियान्तरं, तदनन्तरं संयोगनाशः, तदनन्तरं विभागः इति क्रमः स्यात्। परन्तु प्रथमकर्मणः विभागानन्तरं संयोगोत्पत्त्यनन्तरं नष्टत्वात् पुनः कर्मान्तरं जनयितुं न शक्नोति। अस्मिन् क्षणे कर्मान्तरं जनयितुं न शक्नोति। एवं क्रमं पश्यामश्चेत् प्रथमं क्रिया, क्रियातो विभागः, विभागात् पूर्वसंयोगनाशः, तदनन्तरम् उत्तरदेशसंयोगः, तदनन्तरं क्रिया। द्वितीयक्रियायाः प्रथमक्रियायाः मध्ये चतुर्णां क्षणानां व्यत्यासः अस्ति, भेदः अस्ति। एवं चतुर्णां क्षणानां मध्ये यः अन्तरायः अस्ति, अन्तरम् अस्ति, तदन्तरं कथं क्रियान्तरं जनयेत् इति प्रश्नः भवति। तस्मात् क्रियान्तरं जनयति इति वक्तुमेव न शक्यते। यदि क्रियान्तरं जनयति इति उच्यते चेत् तर्हि कदा जनयेत्? द्वितीयक्षणं त्यक्त्वा चतुर्थक्षणे जनयति इत्युक्ते हास्यास्पदं भवति। कथं विलम्बः जातः? प्रथमक्षणं संयोगं विभागं जनयति, तदनन्तरं संयोगान्तरनाशः भवति, तदनन्तरं संयोगः, तदनन्तरं क्रियां जनयति इति। एवं विलम्बव्यापारः जडानां न स्वीकृतः। तस्मात् कर्मान्तरं जनयति इति वक्तुमेव न शक्यते। एतत् लाजिकल् डिस्जंक्शन् यदुच्यते तदत्र दर्शयित्वा कर्मसाध्यं न विद्यते। अतएव कर्मान्तरं न जनयति इति अङ्गीकर्तव्यम् इति शास्त्रकारस्य आशयः वर्णितः। अतः द्वितीयं कर्म केन उत्पद्यते? वेगेन उत्पद्यते। वेगः इति गुणान्तरं भवति। तेन कारणेन द्वितीयक्षणादिषु कर्मादिकं जायते इति अस्माभिः स्वीकर्तव्यम्। न द्रव्यं कार्यं कारणं च वदति, नाशयति इत्यर्थः। वदति इत्युक्ते नाशयति इत्यर्थः। द्रव्यं स्वकार्यं कारणं च न नाशयति। एकं द्रव्यम् उत्पन्नं भवति, तत् स्वकार्यमेव नाशयति इति वक्तुं न शक्यते। स्वकार्यं जनयित्वा स्वमेव तद् नाशयति इति कथनं न युक्तं। कारणं स्वकार्यं न नाशयति। यथा अन्यथा तन्तुः पटं नाशयति। पटम् उत्पाद्य कथं नाशयति? तस्मात् द्रव्यं तन्तुः स्वकार्यं पटं कदापि न नाशयति। नाशयति चेत् उत्पादयति कथं? तस्मात् द्रव्यं द्रव्यान्तरं नाम स्वकार्यभूतद्रव्यान्तरं न नाशयति। एवं स्वकारणमपि पटः उत्पन्नं तन्तुं नाशयति चेत् स्वमेव नष्टं भवति, स्वमपि नष्टं भवति। तस्मात् तन्तुः पटः स्वकारणीभूतं तन्तुं न नाशयति। द्रव्यं स्वकार्यमपि न नाशयति, स्वकारणमपि न नाशयति। एवञ्च कार्यकारणभावापन्नयोर्द्रव्ययोः वद्यबाधकभावसम्बन्धो नास्ति इत्यर्थः। एवमपि एकः विशेषः एवं गुणेषु दृश्यते। जनकीभूतगुणं स्वजनितः गुणः पूर्वगुणं नाशयति, अर्थात् स्वजनकीभूतगुणं नाशयति, तन्नाशयति। परन्तु अत्र तावत् द्रव्यं द्रव्यान्तरं नाम स्वकार्यभूतं द्रव्यं वा स्वकारणभूतं वा न नाशयति। एतत् सर्वं किमर्थम् उच्यते? अस्माकम् एतत् सर्वं एतत् अस्माभिः किमर्थम् परन्तु बौद्धानां मते एकस्यां परम्परायां द्रव्यमेव द्रव्यान्तरं नाशयति। कार्यकारणत्वेन भवन्तः स्वीकुर्वन्तु मावन्तु। एतत् परम्परा या वर्तते, घटपरम्परा या वर्तते, क्षणिकघटपरम्परा या वर्तते, प्रथमघटेन द्वितीयक्षणः यदा जातः प्रथमघटः तथा न भवति, द्वितीयक्षणे तृतीयघटः न भवति। एवं क्रमेण एकैकस्मिन् क्षणे एकैक एव घटः, सः घटपरम्परा वर्तते। घटपरम्परा एव घटः इति भासते। अतः कोऽपि सर्वेपि घटाः क्षणिकाः भवन्ति। एकः घटः घटान्तरं न सहते, विरोधः अस्ति तयोः। एकस्मिन् क्षणे घटद्वयं न भवति, अत एव क्षणिकत्वम्। अतः एवं रीत्या जनानां मनसि भ्रमः स्यात्, द्रव्यं द्रव्यान्तरं नाशयति इति स्यात् बौद्धमतवत्। तन्नास्यात् इति कृत्वा द्रव्यं न द्रव्यं कार्यं कारणं च वदति इति स्पष्टरूपेण तन्निषेधः कृतः। एवञ्च एतत्तु बौद्धमतजनितवासना निराकरणाय एतादृशसूत्राणि कृतानि सन्ति। उभयथा गुणाः गुणाः कथं भवन्ति इत्युक्ते उभयथा, अर्थात्
कार्यवध्याः भवन्ति, कारणवध्याश्च भवन्ति। आद्य शब्दादीनां कार्यवध्यत्वं पूर्वशब्दः उत्तरगुणेन नाश्यति, सशब्दः पुनः उत्तरगुणेन नश्यति, एवं क्रमः। प्रथमशब्दः उत्पन्नः, द्वितीयशब्दः जनितः यदा तदा पूर्वशब्दः नष्टः, तृतीयशब्दः तृतीयशब्दः यदा उत्पन्नः पूर्वशब्दः द्वितीयशब्दः नष्टः, चतुर्थशब्देन पूर्वशब्दः तृतीयशब्दः नाशितः, एवम् उत्तरोत्तरगुणः उत्तरोत्तरशब्दः पूर्वपूर्वशब्दान् नाशयति। एवमेव ज्ञानस्थलेपि पूर्वपूर्वज्ञानम् उत्तरोत्तरज्ञाने नश्यति। एवं क्रमेण एकस्मिन् ज्ञानपरम्परायाम् एकं ज्ञानमेव भवति आत्मनि। द्वितीयक्षणे द्वितीयज्ञानं, तृतीयक्षणे तृतीयज्ञानं, तत् उत्तरज्ञानं पूर्वज्ञानं नाशयति। एवं सर्वमपि कार्यवध्यं भवति। सर्वे गुणाः कार्यवध्याः आत्मनि आकाशे च ये गुणाः सन्ति ते गुणाः स्वकार्येण वध्याः नश्याः भवन्ति। शब्दः एवं ज्ञानं, ज्ञानेच्छादयः एवं एते सर्वे क्षणिकाः भवन्ति, उत्तरगुणनाश्याः भवन्ति, उत्तरगुणेन नश्यन्ति, उत्तरगुणनाश्याः इत्युच्यन्ते। परन्तु अन्तिमः यः शब्दः सः पूर्वशब्देन नश्यति, अर्थात् कारणेनैव स्वकारणेनैव तस्यापि नाशः। अतएव स्वयमेव नष्टं किमर्थं तथा अङ्गीकृतम् इत्युक्ते स्वयमेव नष्टं स्वस्य नाशकमिति स्वीकर्तुं न शक्यते इत्यतः अगत्य अन्तिमशब्दस्य पूर्वशब्दः नाशकः इति स्वीकृतम्। एवञ्च सर्वेषां शब्दानाम् उत्तरोत्तरशब्दाः नाशकाः, अन्तिमशब्दस्य च पूर्वशब्दः कारणीभूतशब्दः नाशकः इत्येवम् अन्यत्रापि एवमेव अन्तिमज्ञानं यदा जायते, चरमज्ञानं यदा जायते तत्पूर्वज्ञानेन चरमवृत्तेरपि नाशः, चरमज्ञानस्यापि नाशः इति स्वीकर्तव्यं। उभयथापि कारणवध्यत्वमपि अन्त्यस्य कारणवध्यत्वं तत्पूर्वेषां कार्यवध्यत्वं च अङ्गीकरणीयमिति एवं शास्त्रकारस्य आशयः। कार्यविरोधी कर्म गुणानां कार्यकारण उभयविरोधित्वमुक्त्वा कर्मणः कार्यविरोधित्वम् आह। अर्थात स्वजन्य उत्तरसंयोगनाश्यं भवति कर्म। कर्म कदा नष्टं भवति इति चेत् यदा कर्मणः कार्यं जायते तदा कार्यादेव कर्मणः नाशः। यथा यदा कर्म जातं, विभागः जातः, उत्तरसंयोगः भवति, उत्तरदेशसंयोगरूपेण कार्येण पूर्वकर्मणः नाशः। एवं सर्वत्रापि क्रिया स्वयमेव न नश्यति, अपितु स्वफलेन नश्यति। स्वफलं जनयित्वा सः नश्यति, फलद्वारा तस्य नाशः स्वीकृतः। एवञ्च गुणद्वारा कर्मणां नाशः। कार्यं नाम कर्मणां कार्यं तावत् गुणः वा द्रव्यं वा भवति। द्रव्यं गुणस्तु भवति, परन्तु द्रव्यं द्रव्याणामपि भवति। द्रव्यं कुत्र कर्मणः जन्यं विभागे नास्ति। कर्मणः जन्यः फलं कार्यं केवलं गुणादिगुणः, तद् गुणेन कर्मणः नाशः इत्येव स्वीकृतं। द्रव्यं न नश्यति, द्रव्यं न फलम्। एवञ्च कार्यविरोधी कर्म, कार्यं गुणः एव, अर्थात् उत्तरविभागः अथवा उत्तरदेशसंयोगश्च, उत्तरदेशसंयोगः अथवा पूर्वदेशविभागः इत्यद्वयमेव तस्य कार्यं, तद्वारा एव कर्मणः नाशः स्वीकृतः। क्रियागुणवत् समवायिकारणम् इति द्रव्यलक्षणम्। इतः आरभ्य एतावत्पर्यन्तम् अस्माभिः कृतं कार्य एतत् स्वीकृतम्। एतावत्पर्यन्तम् एतादृश सूत्राणि उक्तानि, अर्थात् कन्स्ट्रेंट्स् एंड एक्सियम्स् उक्तानि सन्ति। इतः परं द्रव्यलक्षणम् आरब्धं। तत्र अस्माभिरपि साधर्मवैधर्मप्रकरणे अन्तिम भाष्यपर्यन्तं पठितं। तदनन्तरं द्रव्यलक्षणं तत्रापि आरब्धं। 15 सूत्रादारभ्य अत्रापि द्रव्यलक्षणम् आरब्धम्। इतः परम् अग्रिमपर्याये वयम् पाठमारभ्य एतत् पठामः। अद्य अहं कांश्चित् प्रश्नान् पुनः स्वीकरिष्यामि।
तत्र ते प्रश्नाः भवन्ति ते प्रश्नाः भवन्ति हा नवमः प्रश्नः पृथिवी पृथिवी गुण प्रमाण प्रकरणम् प्रशस्तपादभाष्ये एते च गुणविनाशा गुणविनिवेशाधिकारे रूपादयः गुणविशेषाः सिद्धाः चाक्षुषवचनात् सप्तसङ्ख्यादयः पतनोपदेशात् गुरुत्वम् अद्भिः सामान्यवचनात् द्रवत्वम् उत्तरकर्मवचनात् संस्कारः इति किञ्च प्रायशः अत्र प्रश्नः रूपादीनां प्रत्यक्षप्रमाणं गुरुत्वस्य अनुमानप्रमाणम् इति तु अवगतं द्रवत्वे संस्कारे किं प्रमाणम् द्रवत्वे संस्कारे च किं प्रमाणं सत्यम् इति स्पष्टीकुर्वन्तु अयं प्रश्नः एवञ्च इदानीं रूपादिप्रत्यक्षे रूपादीनां सत्त्वे किं प्रमाणं प्रत्यक्षमेव प्रमाणम् अहं प्रत्यक्षेण पश्यामि अतः रूपमस्ति नीलरूपमस्ति गुरुत्वमस्ति इत्युक्ते किं प्रमाणम् अनुमानं प्रमाणम् अस्माभिः अनुमानेन गुरुत्व अतीन्द्रियादिगुणाः दृश्यन्ते द्रवत्वे किं प्रमाणं द्रवत्वं दृश्यते सांसिद्धिकं द्रवत्वं नैवित्तिकद्रवत्वं च दृश्यते प्रत्यक्षसिद्धं तत् संस्कारे किं प्रमाणम् इत्युक्ते संस्कारः न प्रत्यक्षसिद्धः स्मृतिः प्रत्यक्षसिद्धा अतः स्मृत्या अनुमीयते संस्कारः स्मृतेः संस्काराभावे अनुत्पादात् संस्कारः स्मृतिं प्रति कारणम् इति कृत्वा स्मृतेः प्रत्यक्षसिद्धसिद्धायाः स्मृतेः साधनाय वक्तुं न शक्यते इदानीम् अद्य मया प्रातः मया गजः मम कार्यालयात् पूर्वं गजो दृष्टः इति दृष्टः इति स्मर्यते एतादृशस्मृतिः प्रत्यक्षसिद्धा एतस्य कारणं किं पूर्वानुभवः पूर्वानुभवस्तावत् अधुना नष्टः तर्हि कथमयं प्रत्यक्ष इयं स्मृतिः उत्पद्यते इति पृष्टे पूर्वानुभवजनितसंस्कारवशात् इयं स्मृतिः उत्पद्यते इति अस्माभिः अनुमानद्वारा एव संस्कारः अनुमीयते संस्कारे किमपि प्रत्यक्षादिरूपं प्रमाणं नास्ति इति उत्तरम् एवं द्वितीयः प्रश्नः मीमांसकानां दुर्दुरूढानां मतं निरस्तमिति लिखितम् उदयनाचार्यैः तेषां कः पक्षः अस्मिन् विषये इति ज्ञातुं कामोऽस्मि किरणावल्याम् एवमुक्तमस्ति नान्यस्येति प्रत्यक्षमेव सोपत्तिकं द्रवत्वे निरन्तरो गतिसन्तानैव वेगव्यवहारहेतुरिति मीमांसक दुर्दुराणादिप्रतिपत्तिदासाय कारलिङ्कानुमानं संस्कारः इति एवम् मीमांसक कारलिंगक अनुमानं संस्कारः इति मीमांसकानां मतोदासाय कारलिंगक अनुमानं संस्कारः एव तत्र मीमांसकानां मतं किं मीमांसकानां मतं संस्कारः किं रूपः प्रत्यक्षादिना जनितः संस्कारः तज्जन्यः स्मृत्यादिकं स्मृत्यादिकं ज्ञानं तज्जन्यं भवति इति सर्वैरङ्गीकृतम्
तत्र कार्यलिङ्गक अनुमानं संस्कारः, संस्कारे संस्कारे कार्यलिङ्गक अनुमानं कारणम् इति उक्तं। यथा कार्यं लिङ्गं, कार्यं नाम स्मृतिः, तदेव लिङ्गं यस्य तत् कार्यलिङ्गकम्। एवञ्च कार्यलिङ्गक अनुमानं संस्कारे प्रमाणम् इतिवत् प्रमाणं दर्शितम्। यथा अन्यत् रूपादिषु प्रत्यक्षं पतलिङ्गकं गुरुत्वं, पतलिङ्गक अनुमानं गुरुत्वम् इति यथा, तथा कार्यलिङ्गक अनुमानं संस्कारे प्रमाणमिति दर्शितम्। मीमांसकानां मतं किम् इति प्रश्नः। मीमांसकानां मतं भिन्नं स्यात्। वस्तुतः मीमांसकमते मतद्वयमस्ति। एकं प्रभाकरमतम्, अनन्तरं भाट्टमतं। भाट्टमतरीत्या ज्ञानमपि न प्रत्यक्षं। भाट्टमतरीत्या ज्ञानद्वारापि ज्ञानमपि न प्रत्यक्षम् इत्यतः। ज्ञानं क्रिया, क्रियायाः प्रत्यक्षत्वं तैः न स्वीकृतम्। एवञ्च ज्ञानमपि प्रत्यक्षं नास्ति, स्मृतिरपि प्रत्यक्षं नास्ति। स्मृतेरपि प्रत्यक्षतः अनुभवः नास्ति। एवञ्च स्मृतेरपि अनुमानगम्यत्वमेव अस्ति। एवञ्च तद्वारा संस्कारः ऊहितुं शक्यते इत्यपि नास्ति तेषां मते। तेषां मतेन वस्तुतः फलं नाम ज्ञातता। ज्ञातता तावत् प्रत्यक्षस्थले एव जायते। प्रत्यक्षस्थले ज्ञातता द्वारा ज्ञातालिङ्गकम् अनुमानेन किम् अनुमीयते? ज्ञानम् अनुमीयते। ज्ञानद्वारा अस्माभिः विषय अन्यत् सर्वम् अनुमीयते। परन्तु स्मृतिस्थले तदपि वक्तुं न शक्यते। स्मृतेः ज्ञातता रूप फल जनन शक्तेरभावात्। एवञ्च स्मृतेः ज्ञातता नास्ति, ज्ञातारूप फलं नास्ति। ततः स्मृतेः ज्ञातता बलेन स्मृतेः अनुमानम् इति नास्ति, स्मृतिबलेन संस्कारानुमानम् इति नास्ति इति अन्यः एव क्रमः मीमांसकमतेन वक्तव्यो भवति। न तु अयम् अनुमानद्वारा संस्कारस्यापि ग्रहणं न शक्यते इति मीमांसकमतरीत्या। एवं रीत्या कथञ्चिदपि साधयितुं न शक्यते। परन्तु वैशेषिकरीत्या तावत् अवश्यमेव संस्कारः साक्षात् स्मृत्यादिकार्येण अनुमातुं शक्यते इति अयं भेदस्तु सिद्धः। परन्तु मीमांसकमतरीत्या संस्कारः कथं साधनीयः इति तु विषये अहं पुनरेकवारम् अन्यं कञ्चित् विद्वांसं पृष्ट्वा अहं भवतां प्रश्नस्य समाधानं कथयिष्यामि। इदानीं तावत् एवं न कर्तुं न शक्यते इति ज्ञातम्। तदनन्तरं वैशेषिक अभिसम्बन्धः इति प्रश्नः कृतः। अभिसम्बन्धप्रश्नस्य उत्तरं मया दत्तमिति मन्ये। समवायसम्बन्धः तत्र वक्तव्यः। समवायसम्बन्धार्थं न तु एकार्थसमवायसंयुक्तसमवायादेः इत्यस्य कोऽर्थः। पृथ्वीत्वाभिसम्बन्धादित्यस्य पृथ्वीत्वं नाम सामान्यं, पृथ्वीत्वसामान्यं, तेषाम् अभिसम्बन्धः समवायः स्वीकर्तव्यः। न तु एकार्थसमवायसंयुक्तसमवायादेः अर्थात् परम्पराग्रहणं न स्यात्। पृथ्वीत्वाभिसम्बन्धः नाम पृथ्वीत्व साक्षात् समवायसम्बन्धः एव स्वीकर्तव्यः। न तु एकार्थ समवायः नाम एकस्मिन्नेवर्थे समवायसम्बन्धेन स्वसंयुक्त अथवा स्वसमवेत समवायः। यथा उदाहरणं स्वं नाम पृथिव्यां गन्धः, तत् स्वसमवायी स्वं गन्धः, स्वसमवायी पृथिवी, तत्समवेतः अन्यधर्मः, तत्समवेतत्वम् अन्यस्मिन् धर्मे। पृथिव्यां रूपमस्ति। एवञ्च रूपगन्धयोः स्वसमवायि समवेतत्वम् इति अर्थः। स्वसमवायि समवेतत्वम् इति सम्बन्धः वक्तुं शक्यते। अथवा संयुक्तसमवायः, यथा स्वं जलं स्वसंयुक्तं संयुक्ता पृथिवी तत्समवायः इत्येवं रीत्या क्रमशः स्वसंयुक्तसमवायादि परम्परासम्बन्धेन वा स्वसमवायि समवेतत्वादि परम्परासम्बन्धेन वा सम्बन्धः पृथ्वीत्वसम्बन्धः न वक्तव्यः, तद् अन्यत्रापि गच्छति। अतः साक्षात् समवायसम्बन्धः एव अत्र स्वीकर्तव्यः
इति साक्षात् समवायसम्बन्धे अभिप्रेतः इत्यर्थम् अत्र अभिसम्बन्धशब्दः प्रयुक्तः इति तत्र उक्तम्। एवं किरणावली रहस्य टीका सहायेन अवगतं भागासिद्धिः व्याप्तं सत्यं भागासिद्धि पश्यन्तु लक्षणे दोषत्रयं लक्षणं नाम अतिव्याप्तिः अव्याप्तिः अतिव्याप्त्यव्याप्ति असंभव दोषत्रय रहितः धर्मः असाधारण धर्मः लक्षणम् इति लक्षणस्य लक्षणम् अस्तु वा अव्याप्ति लक्षणे अव्याप्तिरस्ति चेत् तल्लक्षणम् उपयुज्य यदि अनुमानं क्रियते इतर भेद साधनं क्रियते तदानीम् अनुमाने भागासिद्धिर्भवति लक्षणे अव्याप्तिर्दोषश्चेत् अनुमाने भागासिद्धिः लक्षणे अतिव्याप्तिश्चेत् अनुमाने व्यभिचारः लक्षणे असंभवश्चेत् अनुमाने पक्षधर्मत्वाभावः अर्थात आशयसिद्धिर्न पक्षे साध्याभावः अर्थात पक्षे साध्याभावना पक्षधर्मत्वासिद्धिः एवञ्च अनुमाने यदि दोषत्रयं भवति अनुमाने अव्याप्तिर्भवति चेत् अनेव क्षम्यतां लक्षणस्य अव्याप्तिर्भवति चेत् अनुमाने भागासिद्धिः अनुमाने भागासिद्धिरश्चेत् तस्य हेतोः यल्लक्षणं भवति तद् लक्षणस्य अव्याप्तिः इति तयोः सामानाधिकरणम् उच्यते ज्ञातं खलु लक्षणमेव तत्र हेतुरनुमाने हेतुर्भवति यदि यस्य लक्षणम् उच्यते तस्य अव्याप्तिर्दोषः अस्ति चेत् अनुमाने भागासिद्धिर्भवति अतिव्याप्तिदोषः वर्तते चेत् अनुमाने व्यभिचारो भवति असंभवः अस्ति चेत् अनुमाने पक्षधर्मत्वासिद्धिर्भवति एवं क्रमेण दोषः अस्माभिः तयोः भागासिद्ध्यव्याप्तिः इति तयोः सामानाधिकरणं दर्शितमस्ति क्रियावद्द्रव्यमित्येतावत् तावतैव लक्षणे कृते क्रियाविहीनेषु गुणवत्सु समवायिकारणेषु द्रव्येषु अव्याप्तिः इति आक्षेपस्य अर्थः सत्यम् भागासिद्धशब्दस्य कोऽर्थः इत्यस्य अर्थः एवमेव सत्यम् लक्षणे तावत् लक्षणे पर्यवसाने क्रियमाणे अव्याप्तिरिति पर्यवस्यति परन्तु अनुमाने तस्यैव अर्थः भागासिद्धिर्भवति इति सत्यं भवता उक्तं सम्यक् एवं प्रशस्तपादभाष्ये अपरः प्रश्नः एकः पृथिवीगुणप्रमाणानि एते च गुणनिवेशाधिकारे रूपादयः गुणविशेषाः सिद्धः चाक्षवचनात् संख्यादयः पतनोपदेशात् गुरुत्वम् अद्भिवचनात् सामान्यवचनात् द्रव्यत्वम् उत्तरकर्मवचनात् संस्कारः इति तत्र गुरुत्वद्रवत्व संस्काराणां प्रमाणानि न स्पष्टानि एवं गुरुत्वद्रवत्व गुरुत्वस्य तावत् पतनोपदेशात् गुरुत्वं पतनम् इति यदुच्यते पतनं फलं पतनम् अस्ति चेत् पतनकारणीभूतः गुणः गुरुत्वं तस्मात् पतनकार्येण गुरुत्वस्य अनुमानं क्रियते इत्यतः अनुमानप्रमाणं दर्शितम् इत्यर्थः पतनोपदेशात् गुरुत्वम् इत्यस्य पतनरूपकार्योपदेशात् तद्वारा अनुमानद्वारा अनुमानप्रमाणेन गुरुत्वं सिद्ध्यति इत्यर्थः एवं अद्भिः सामान्यवचनात् गुरुत्वं द्रवत्वं क्षम्यतां द्रवत्वं तावत् प्रत्यक्षं तत् यतः सर्वेषु अप्सु सामान्यरूपेण द्रवत्वं सिद्ध्यति सर्वं द्रवति इति प्रयोगात् तद्वारा प्रत्यक्षादेव द्रवत्वं सिद्ध्यति उत्तरकर्मवचनात् संस्कारः तत्र उत्तरकर्म इति यदुक्तम् अर्थात् उत्तरं फलं तदुत्तरं फलं यदस्ति तद्वारा अनुमेयः भवति संस्कारः इत्यर्थः संस्कारः तावत् केवलं ज्ञानकारणीभूतस्मृतिकारणीभूतसंस्कारः न स्वीकर्तुं शक्यते एवम् उत्तरकर्मकारणीभूतः संस्कारः अन्यः वेगाख्यः संस्कारः भवति खलु तदर्थम् उत्तरकर्म यत्र अस्ति द्वितीयादिकर्म तत् कारणीभूतः गुणः वेगाख्यः संस्कारः तदत्र उच्यते वेगाख्यसंस्कारस्यापि अनुमानद्वारा एव अनुमानं कथं कर्तुं शक्यते उत्तरकर्म एव तत्र अनुमानं तद्वारा संस्कारः अनुमीयते इत्यर्थः अत्रापि अद्भि सामान्यम् इत्यत्र वचनादपि द्रव्यत्वम् इत्यस्य एकनिमिषं सामान्यं तदेकं पश्यामः मम तावत् प्रत्यक्षमेव इति चिन्तयामि
परन्तु अत्र द्रवत्वे निरन्तरो गतिसन्तान एव वेगव्यवहारहेतुः इति वेगव्यवहारहेतुः द्रवत्वे निरन्तरः गतिसन्तान एव वेगव्यवहारहेतुः गतिपरम्परा गतिसन्तान एव निरन्तरः गतिसन्तानः एव वेगव्यवहारहेतुः प्रत्यक्षमेव प्रत्यक्षमेव इति मन्ये तत् अन्यप्रमाणं नास्ति प्रत्यक्षमेव तत् द्रवत्वे निरन्तरः गतिसन्ताने व्यवहारहेतुः इति कार्लिङ्गकनुमानं तत्तु सत्यं तत्तु वेगव्यवहारहेतुः गतिसन्ताने एव तस्मात् तत्र तावत् चिन्ता नास्ति मीमांसकमतं परन्तु द्रवत्वे तावत् प्रत्यक्षमेव एतावदेव मन्ये अन्यान् प्रश्नान् अहम् अग्रिमपर्याये स्वीकरिष्यामि अत्र कोऽपि प्रश्नः अस्ति वा अन्यः प्रश्नः अस्ति वा धवल महोदय आत्मानम् अन्म्यूट् कृत्वा प्रष्टुं शक्नोति अन्म्यूट् करणीयः अन्यः कोऽपि प्रष्टुम् इच्छति केपि हस्तम् उद्घाटितवन्तः प्लीज अनम्यूट योरसेल्फ नोकिया 6.1 सर नमो नमः श्रूयते वा आम श्रूयते यस यू कैन आस्क सर अद्यतनपाठविषयकं मम प्रश्नः नास्ति पूर्वं भवद्भिः ऊनविंशतितमसूत्रं पाठितं तत्र उपस्कारवृत्तौ यदस्ति कर्मणान्तु वह्न्यादिनोदनाभिघातगुरुत्व इत्यादि अस्य अर्थः किञ्चित् बोधयन्तु तो नोकिया नाम्ना न गृह्यते भवत्याः नाम किम् अहं शारदा अस्मि अत्र भवत्या उपस्कारव्याख्याने कर्मसाध्यं न भवति इत्यत्र वा नास्ति ऊनविंशतितमे सूत्रे तथा गुणः इति तथा गुणः ऊनविंशतितमे सूत्रे उभयथा गुणः नास्ति तथा गुणः अग्रे आम् अग्रे तथा गुणः इति तथा गुणः पुनरेकवारं तत्र यद् मध्ये कर्मणान्तु वह्न्यादिनोदनाभिघातगुरुत्वद्रवत्वसंस्कारादृष्टवदिति यदस्ति एवमेव कर्मणान्तु वह्न्यादिनोदनाभिघातगुरुत्वद्रवत्वसंस्कारादृष्टवदात्मसंयोगप्रयत्नवदात्मसंयोगाद्यनुसमायकारणकत्वं यथायथं स्वयमोहनीयम् तत्र क्रमः उक्तः कर्म असमवायिकारणं भवति कर्म असमवाय गुणः कर्म च यदि द्वयम् असमवायिकारणं भवति द्रव्यं यदा जायते तदा गुणः संयोगः असमवायिकारणं भवति यथा तन्तुद्वय संयोगः पटं जनयति
एवमेव कर्मणः अपि समवायिकारणत्वं तु नास्ति द्रव्यवत् गुणवद् असमवायिकारणत्वं स्वीकृतं कस्य कृते असमवायिकारणत्वं कर्मणाम् असमवायिकारणत्वं कस्य कृते इति चेत् कारणत्वं कारणकत्वम् क्षम्यताम् कर्मजननेपि कर्मजनने गुणाः असमवायिकारणं गुणजनने कर्म असमवायिकारणं द्रव्यजननेपि एवमेव भवति द्रव्यजननेपि संयोगः गुणः असमवायिकारणं क्वचित् संयोगादिजनने कर्म असमवायिकारणं विभागादिजनने कर्म असमवायिकारणं कर्मणः जनने गुणः असमवायिकारणं कुत्र कुत्र किं कारणं भवति असमवायिकारणं भवति इति पट्टिका कृता तेन यथा क्वचित् वह्न्यादि नोदनाभिघातः गुरुत्वं द्रवत्वं क्वचित् संस्कारः अदृष्टवद् आत्मसंयोगः प्रयत्नवद् आत्मसंयोगः इत्यादिकम् असमवायिकारणं भवति कर्मणः कुत्र कुत्र किम् असमवायिकारणं भवति इति यथा यथं स्वयमूहनीयम् इत्युक्तम् उदाहरणं कुत्र इदानीं जले असमवायिक जले तावद् एतत् जायते कर्म जायते जले जले कर्म कथं जायते यदा जले पाकः क्रियते तर्हि कर्म जायते तत्र वह्न्यादि नोदनाभिघातद्वारा जले कर्म जायते यदा जलं जलं तावत् यदा अग्नेः उपरि स्थाप्यते किञ्चित् कालानन्तरं जले कर्म दृश्यते सादृशी क्रिया क्वथनक्रिया जले क्वथनक्रिया या अस्ति सा क्रिया तत्र कारणं किम् अस्ति असमवायिकारणं किम् अस्ति इत्युक्ते वह्न्यादि नोदन अभिघातः तत् कारणम् एवञ्च जलकर्मणः जले क्वथनरूपकर्मणः वह्न्यादि नोदनाभिघात असमवायिकारणकत्वम् अस्ति इत्यर्थः अर्थात् वह्न्यादि नोदनाभिघातः असमवायिकारणं यस्य कर्मणः तत् कर्म वह्न्यादि नोदनाभिघात असमवायिकारणकम् एवमेव उदाहरणान्तरं स्वीकृतं यत्र गुरुत्वं कारणं यत्र पतनं क्रिया फलं पतति तत्र गुरुत्वम् असमवायिकारणं फलपतने गुरुत्वम् असमवायिकारणम् अतएव गुरुत्वं फलस्य फलपतनस्य असमवायिकारणम् इत्यर्थः पतनं गुरुत्व असमवायिकारणकम् एवमेव यदा नदी द्रवति अथवा जलं स्रवति तत्र द्रवत्वम् असमवायिकारणम् एवमेव यत्र द्वितीयादि पतनादिकं जायते तत्र वेगाख्य संस्कारः असमवायिकारणम् परमाणु क्रिया जायते तेन घटादिकम् उत्पद्यते कथं घटादिकम् उत्पद्यते परमाणु कथं क्रिया जाता प्रथम क्रिया कथं जाता परमाणु इत्युक्ते अदृष्टवद् आत्मसंयोगः तत्र असमवायिकारणम् कश्चित् यः भोक्ता अदृष्ट भोक्ता वर्तते घटं यः भुङ्क्ते अन्ते तस्य अदृष्टं यदस्ति तद्वारा अदृष्टवद् आत्मसंयोगः तत्र घटपरमाणु अस्ति इत्यतः तेन कारणेन घटपरमाणुषु क्रिया जाता तत् क्रिया घटः उत्पन्नः अतएव अदृष्टवद् आत्मसंयोग असमवायिकारणं कारणकं भवति तत्कर्म परमाणुगतं कर्म क्वचित् प्रयत्नवद् आत्मसंयोगः यथा कुलालादि प्रयत्नेन यत्र घटे परमाणु संयोगः जाता तदनन्तरं घटः उत्पन्नः तत्र प्रयत्नवद् आत्मसंयोगः यत्र कस्यापि प्रयत्नः न दृष्टः कुत्रचित् कानने किञ्चित् उत्पन्नं फलं तत् फलं वयं भुञ्जीमहे कथं तत्र फलोत्पत्त्यर्थम् अपेक्षित
कर्मादिकं जातम् इत्युक्ते तत् अदृष्टवदात्मसंयोगेन जातम्। एवञ्च यत्र किमपि कारणं न दृश्यते अदृष्टवदात्मसंयोगः कारणं, यत्र प्रयत्नवशात् जायते तत्र प्रयत्नवदात्मसंयोगः असमवायिकारणम् इति कृत्वा कर्मणां नाना असमवायिकारणानि दर्शितानि सन्ति। तदेव एतस्याः पङ्क्तेः अर्थः। अवगतं वा? आं सर्। अनन्तरं यत् फलस्य पतनक्रियायां गुरुत्वम् असमवायिकारणं भवति, तदानीं समवायिकारणं किं भवति? फलस्य समवायिकारणं, पतनस्य समवायिकारणं तावत् फलमेव। यदा फलं पतति तर्हि पतनस्य समवायिकारणं फलमेव, असमवायिकारणं गुरुत्वम्। सर्, अनन्तरं नोदन अभिघात इति पदद्वयम् अस्ति चेत् एतयोर्भेदः कः? इत्युक्ते उदाहरणं किं भविष्यति इति? वह्न्यादिषु नोदनमस्ति, पृथगपि स्वीकर्तुं शक्यं, परन्तु वह्न्यादिनोदनेन जले अभिघातः जायते। वह्नेः नोदनं नाम वह्निप्रवेशः, तत्र जलगतपरमाणुषु वह्नेः संयोगः, वह्नेः संयोगः, वह्निकणानां संयोगः जले, तेन अभिघातः जायते, परस्परम् अभिघातः जायते जलकणयोः। तदानीं तत्र क्वथनं जायते, अन्यथा न भवति खलु। अतः वह्न्यादिनोदनाख्यः यः संयोगः, नोदनः संयोगः, वह्न्यादिनोदनाख्यः यः संयोगः तदभिघातेन, तत्र परमाणुषु यः अभिघातः जायते तद्वारा, अभिघातः नाम परमाणुषु जायमानः संयोगविशेषः, घट्टनाख्यः संयोगविशेषः, तेन कर्म जायते। सर्, अनन्तरं यद् क्वचित् एकस्यापि गुणस्य त्रयाणां द्रव्यगुणकर्मणाम् आरम्भकत्वं, तद् यथा एतद् वेगवत्तुल्यपिण्डसंयोग, अस्यापि अर्थः किञ्चित्? क्वचित् एकस्यापि गुणस्य त्रयाणां द्रव्यगुणकर्मणाम् आरम्भकत्वं दृश्यते। एकस्यैव गुणस्य त्रयाणाम् आरम्भकत्वं मिलित्वा। उदाहरणं तद्यथा वेगवत्तूलपिण्डसंयोगः तूलपिण्डान्तरे कर्म करोति, द्वितूलकञ्च द्रव्यमारभते तत्परिमाणञ्च। सम्यक्, सुन्दरमस्ति। वेगवत्तूलपिण्डसंयोगः, पश्यतु, तत् किञ्चित् प्राचीनम् उदाहरणं। यथा तूलम् इत्युक्ते, तूलं जानाति खलु, तत् कॉटन इति, कॉटन् रुई हिंदी भाषायां रुई। तत् वेगवत्तूलपिण्डसंयोगः, तूलपिण्डः भवति। यथा तन्तुनिर्माणकाले पूर्वं तूलपिण्डं स्वीक्रियते, रुयिपिण्डं स्वीक्रियते किञ्चित्। तत्र तत् रुयिपिण्डं कस्यचित् यन्त्रस्य उपरि संस्थाप्यते, तदानीं तत्र वेगः सम्पाद्यते, क्रिया। तदा शनैः ततः तत्तूलं बहिर्निर्गत्य तन्तुरूपं प्राप्नोति। दृष्टवती वा तद् यन्त्रं? तदानीं ज्ञायते। तदानीं वेगवत्तूलपिण्डः कश्चिदस्ति तत्र, तस्य संयोगः तद्वारा तन्तुः जायते। अर्थात् द्वितूलकं नाम तन्तोः उत्पत्तेः पूर्वं यः आकारविशेषः भवति, तन्तुआकारः भवति, तद् द्वितूलकमिति चिन्तितं, यथा द्वणुकमिति वत्, द्वणुकमिति वत्। प्रचयाख्यसंस्कारेण वा तद् वा? प्रचयाख्यसंस्कारः नापेक्षितः इति मन्ये। तत्र वेगः प्रथमसंस्कारः, वेगवत् तूलपिण्डः अस्ति, तस्य संयोगः इदानीम् तस्य संयोगः इदानीम् असमवायिकारणं। तद्वारा समकालमेव किं जायते इति कथयति। एकं जायते तत्र कर्म, कुत्र किं कर्म जायते? तूलपिण्डान्तरे कर्म जायते। तत्र तूलपिण्डद्वयं स्वीक्रियते, तूलपिण्डद्वयं संयोज्य यदा एकं तत्र तन्तुः बहिर्निर्गच्छति, तत्र एवं संघटनं कृत्वा ततः बहिर्निष्कासयति चेत् एकः तन्तुः बहिर्निर्गच्छति।
एवञ्च वेगवत् तूलपिण्डस्य संयोगेन तूलपिण्डान्तरे यत् कर्म जायते तत् कर्मोत्पत्तिः। तदनन्तरं यत् ततः बहिर्निर्गच्छति यत् तन्तुरूपं द्वितूलकम् इत्युच्यते तत् द्रव्यम् आरब्धं। तत् समकालमेव तत् परिमाणं च आरब्धं। तत् तूलं तत् द्वितूलकस्य यत् परिमाणमस्ति तन्तुपरिमाणं तदपि आरब्धम्। एवञ्च किं किम् आरब्धम् इदानीं संयोगेन एकं तावत् पिण्डान्तरे कर्म आरब्धं। तत् समकालमेव द्रव्यमारब्धं द्वितूलकरूपं द्रव्यमारब्धं। द्रव्ये परिमाणम् आरब्धम्। एवञ्च गुणः द्रव्यं कर्म च इति त्रितयम् एकेनैव कारणेन समकालमेव उत्पन्नमिति उदाहरणं दर्शितवान्। तावदेव स्वीकरोतु। अत्र इतोपि विश्लेषणीयं किमपि नास्ति। एतद् उदाहरणान्तरम् अस्माभिः कल्पनीयं। यतः एतेन उदाहरणेन वयं गृहीतुं सम्यक् न शक्नुमः। किमर्थमिति तद् अस्माकं दृष्टिपथं नायाति। You should construct another example, modern example, यत्र एकस्मिन्नेव क्षणे संयोगेन कर्म जायते। अनन्तरम् उदाहरणं कथयितुं शक्यते। घटीयन्त्रं भवति खलु। घटीयन्त्रे द्रव्योत्पत्तिर्नास्ति। यत्र यन्त्रे द्रव्योत्पत्तिरस्ति तादृशं स्थलं यदि स्वीकुर्मः तर्हि एक चक्रसंयोगेन चक्रान्तरे यत् कर्म जायते तदपि तस्मिन् क्षणे जायते। तत्र तस्मिन् यन्त्रे जायमानं यद् द्रव्यम् उत्पद्यमानं यद् द्रव्यं तद् उत्पद्यमान नूतनं द्रव्यमपि उत्पद्यते। तत् परिमाणं च जायते। उदाहरणं बिस्केट् निर्माणयन्त्रं स्वीक्रियताम्। बिस्केट् निर्माणयन्त्रे एकस्मिन् चक्रे वेगः जायते। तद्वारा चक्रान्तरेषु कर्मादिकं जायते। एवञ्च कर्म उत्पन्नं। बिस्केट् रूपं द्रव्यम् उत्पन्नं। तस्मिन् क्षणे तत् परिमाणमपि जातम्। एतत् उदाहरणं स्वीकृत्य द्रव्यं कर्म गुणश्च समकालमेव एकेन गुणेनैव उत्पन्नम् इति उदाहरणं वक्तुं शक्यते। पुनः एकः यत् उपरि अस्ति पार्थिवपरमाणुषु गुणानाम् अग्निसंयोग असमवायिकारणकत्वम् इति। तदानीं समवायिकारणं परमाणवः भवन्ति वा? परमाणुगुणाः न तु परमाणवः। परमाणु क्षम्यतां सत्यं भवत्या उक्तं। समवायिकारणं परमाणुः। पार्थिवपरमाणुः समवायिकारणं गुणाः असमवायिकारणं। सत्यम्। अग्निसंयोगः तत्र असमवायिकारणं। पार्थिवगुणाः कार्याणि पार्थिवपरमाणुः समवायिकारणं। पार्थिवपरमाणुः समवायिकारणं पार्थिवपरमाणुगुणाः जन्यकार्याणि अग्निसंयोगः असमवायिकारणम्। अस्तु सर्। अस्तु अद्यतनपाठं समापयामः। पुनः क्षान्तरे मिलामः। धन्यवादः। नमस्कारः। धन्यवादाः। नमस्कारः सर्वेभ्यः। धन्यवादाः। राम राम।